सर्वेभ्यः नमो नमः। अद्य हम डॉक्टर अनिल कुमार शर्मा प्राध्यापकः राजकीय वरिष्ठोपाध्याय संस्कृत विद्यालय विराटनगरम् भवतः सर्वान् वरिष्ठोपाध्याय कक्षायाः छात्रान् संस्कृत वाङ्मय आदर्श इति पुस्तकाधीनं यत् नीतिशतकं खण्डकाव्यमस्ति तत् पाठयामि। तस्य वर्तमानकालांशे भवतां सर्वेषामपि बालकानां बालिकानां च स्वागतम्। वयं नीतिश्लोकान् पठामः। वने रणे शत्रुजलाग्निमध्ये महार्णवे पर्वतमस्तके वा सुप्तं प्रमत्तं विषमस्थितं वा रक्षन्ति पुण्यानि पुराकृतानि। वने रणे शत्रुजलाग्निमध्ये महार्णवे पर्वतमस्तके वा सुप्तं प्रमत्तं विषमस्थितं वा रक्षन्ति पुण्यानि पुराकृतानि। वने रणे शत्रुजलाग्निमध्ये महार्णवे पर्वतमस्तके वा सुप्तं प्रमत्तं विषमस्थितं वा रक्षन्ति पुण्यानि पुराकृतानि। उपजातीनामकं छन्दः। प्रसंगः अस्ति अत्र कवि वर्णयति संकटकाले पुराकृतानि पुण्यकर्माणि रक्षकाणि भवन्ति। यदि पूर्वं पुण्यकर्माणि अस्माभिः कृतानि सन्ति तानि यदा यदा संकटम् आगच्छति तदा तदा अस्मान् रक्षन्ति इति अत्र श्लोकमाध्यमेन कर्मणामेव महत्त्वं पूर्वकर्मणामेव महत्त्वं प्रतिपादितमस्ति। अत्र पदच्छेदः अस्ति वने रणे शत्रुजलाग्निमध्ये। शत्रवः च जलानि च अग्नयश्च शत्रुजलाग्नयः इत्यत्र अस्ति। शत्रुजलाग्नीनां मध्ये शत्रुजलाग्निमध्ये षष्ठी समासे अस्ति। द्वन्द्वकर्पित षष्ठी तत्पुरुषः। महांश्चासौ अर्णवः महार्णवः कर्मधारयः। महांश्चासौ अर्णवः महार्णवः महासमुद्र। पर्वतमस्तके पर्वतस्य मस्तकं पर्वतमस्तकं तस्मिन् पर्वतमस्तके षष्ठी समासः। स्वपधातु संप्रसारणाधिकरणेन तय प्रत्यय सुप्तं भवति। प्रमद तय प्रमत्तम् अत्रापि तय प्रत्ययान्तं। विषमे स्थितं विषमस्थितं वा रक्षन्ति पुण्यानि पुराकृतानि इति अत्र सामान्यतया पदच्छेदः अस्ति। अन्वयः अस्ति पुराकृतानि पुण्यानि एक कर्तृपदमस्ति। कीदृशानि पुण्यानि पुराकृतानि विशेषणमस्ति। पुण्यानि इति विशेष्यपदस्य पुराकृतानि पुण्यानि रक्षन्ति क्रियापदं तु अन्ते आगच्छति। पुराकृतानि पुण्यानि वने रणे शत्रुजलाग्निमध्ये महार्णवे पर्वतमस्तके वा सुप्तं प्रमत्तं विषमस्थितं वा रक्षन्ति। सरलमस्ति। कर्तृपदम् अन्ते अस्ति अन्तिमचरणे। पुराकृतानि पुण्यानि वने रणे शत्रुजलाग्निमध्ये महार्णवे पर्वतमस्तके वा सुप्तं प्रमत्तं विस्मस्थितं वा रक्षन्ति। क्रमशः अस्ति। प्रथमादारभ्य एतत् रक्षन्ति पर्यन्तं क्रमशः अस्ति। सरलः एव अस्ति अन्वयः। व्याख्यानं कुर्मः। पुरा अर्थात् पूर्वजन्मनि प्राक्काले कृतानि आचरितानि संपादितानि विहितानि
पुण्यानि सुकृतानि पुण्यकर्माणि वने अरण्ये विपिने गहने कान्ये किमपि एकम् रणे संग्रामे समरे शत्रुजलाग्निमध्ये रिपुवारी पावकानां मध्ये रिपुमध्ये जलमध्ये अग्निमध्ये महार्णवे महासमुद्रे पर्वतमस्तके पर्वतशिखरे गिरिशिखरे सुप्तं सुप्तावस्थायुक्तं प्रमत्तं प्रमत्तावस्थायुक्तं विषमस्थितं विषमे स्थितं संकटापन्नं वा जनं रक्षन्ति रक्षां कुर्वन्ति अवन्ति त्रायन्ते। यदि पूर्वं भवन्तः कदाचित् शृण्वन्ति तस्य दुर्घटना अभवत्, भयंकर दुर्घटनायामपि सः सुरक्षितः भवति। तो जनाः वदन्ति सामान्यतया यस्य पूर्वजन्मनां कर्माणि पूर्वकर्माणि उपयोगे आगतानि, अतः विशाल भयंकरे अत्यंत भयंकरे दुर्घटने अपि एषः सुरक्षितः अस्ति। भयंकर दुर्घटनायामपि अयं जनः सुरक्षितः इत्युक्ते पूर्वजन्मनि यानि पुण्याचरणानि कृतानि तानि इदानीं फलन्ति फलितानि। भवन्तः शृण्वन्ति कदाचित् कूपं मरितुं तत्परः भवति कश्चन, कूर्दते किन्तु तस्य कापि हानि न भवति, सुरक्षितः बहिरागच्छति। प्राग्जन्मनि एतस्य भावः अस्ति प्राग्जन्मनि सम्पादितानि सुकृतकर्माणि अरण्यमध्ये रक्षां कुर्वन्ति, युद्धक्षेत्रेऽपि रक्षन्ति, रिपूणां मध्येऽपि रक्षन्ति, जलमध्येऽपि रक्षां कुर्वन्ति, अग्निमध्येऽपि रक्षां कुर्वन्ति, पर्वतशिखरेऽपि कुर्वन्ति, सुप्त अवस्थायामपि शयनं कुर्वन्ति, असावधान अवस्थायामपि और संकटापन्न अवस्थायामपि मनुष्यं पालयन्ति अवन्ति रक्षन्ति त्रायन्ति। शत्रुजलाग्निमध्ये व्याकरणम् अस्माभिः कृतमेव। शत्रवः जलानि अग्नयश्च द्वन्द्व इत्यर्थः द्वन्द्वः अस्ति। तो शत्रुजलाग्नीनां मध्ये शत्रुजलाग्निमध्ये द्वन्द्वगर्भित षष्ठी समासः है। महाञ्चासो वर्णवः है, महार्णवः कर्मधारः अस्ति। पर्वतस्य मस्तकं पर्वतमस्तकं तस्मिन् पर्वतमस्तके षष्ठी समासः है। स्वप धातु तय प्रत्यय और संप्रसारणं भूतो वकारस्य उ पूर्वरूपं भूतो सुप्तः भवति। अत्र द्वितीया एकवचनमस्ति सुप्तं प्रमदतम्। अत्र प्रय उपसर्ग मध् धातु तय प्रत्यय प्रमदतम्। अरण्यम् अटव्यरण्यं विपिनं गहनं काननं वनम्। अटवी अरण्यं विपिनं गहनं काननं वनम्। पर्यायाः सन्ति स्यात् धर्मम् स्त्रियां पुण्य श्रेयसी सुकृतम्। धर्मम् है स्त्रियां पुण्य श्रेयसी पुण्य श्रेयस सुकृत। पर्यायाः सन्ति जाति छंद है। अनुप्रास है अत्र वर्ण साम्य कारणात् अनुप्रास अलंकारः अपि अस्ति। या साधुंश्च खलान् करोति विदुषो मूर्खान् हितान् द्वेषिणः प्रत्यक्षं कुरुते परोक्षममृतम् हालाहलं तत्क्षणात् तामाराधय सत्क्रियां भगवतीं भोक्तुं फलं वाञ्छितम्। हे साधो व्यसनैर्गुणेषु विपुले स्वास्थां वृथा मा कृथा। या साधुंश्च खलान् करोति विदुषो मूर्खान् हितान् द्वेषिणः प्रत्यक्षं कुरुते परोक्षममृतम् हालाहलं तत्क्षणात् तामाराधय सत्क्रियां भगवतीं भोक्तुं फलं वाञ्छितम्। हे साधो व्यसनैर्गुणेषु विपुले स्वास्थां वृथा मा कृथा। शार्दूल विक्रीडितं छन्दः। अत्र प्रसंगे अस्ति कविः सत्कर्मणः समुपादेयता। कवि द्वारा सत्कर्मणां समुपादेयता वर्णिता।
उत्तम कर्मणाम का उपादेयता अस्ति इति एतेन श्लोकेन वर्णितमस्ति। पदच्छेदं कुर्मः। या साधून् च नस्य ऋतु विसर्गे अनुनासिकादिकं भूत्वा सत्त्वानुनासिक संधि अस्ति अत्र। खलान् करोति विदुषः मूर्खान् उत्तरसंधि। हितान् द्वेषिणः। प्रत्यक्षं कुरुते परोक्षम् अमृतं हलाहलं तत्क्षणात्। हालाहलं तत्क्षणात्। हालाहलम् अत्र हा इति भवितव्यं, मन्ये टङ्कणदोषः स्यात्। हालाहलम् इति भवितव्यम्। अत्र हलाहलम् अस्ति। हालाहलं तत्क्षणात्। ताम् आराधय सत्क्रियां भगवतीं भोक्तुं फलं वाञ्छितं। हे साधु, व्यसनैः गुणेषु ऋत्वमस्ति विपुलेषु आस्थां यण संधि अस्ति। उकारस्य वकार है। मा वृथा मा कृथा। अत्र अन्वयं कुर्मः। या खलान् च साधून् करोति। या खलान् साधून् करोति, मूर्खान् विदुषः करोति, हितान् द्वेषिणः। दीपक है भवितव्यम् अत्र, क्रिया दीपक। प्रत्यक्षं कुरुते अमृतम हालाहलम अमृतम तत्क्षणात्। हालाहलम अमृतम कुरुते। अत्रापि हे साधु वांछितं फलं भोक्तुं ताम भगवतीं सत्क्रियाम् आराधय। ताम भगवतीं सत्क्रियाम् आराधय। व्यसनैः गुणेषु विपुलेषु गुणेषु आस्थां वृथा आस्थां मा कृथा। वृथा आस्थां मा कृथा। अर्थात या नाम या सत्क्रिया, उत्तम क्रिया, उत्तम कर्माणि। खलान दुष्ट जनान साधून सज्जनान करोति विदधाति। अर्थात सत्क्रिया दुष्ट जनान अपि साधून कर्तुं शक्नोति। मूर्खान अज्ञान जनान विदुषः ज्ञान विज्ञान पंडितान कर्तुं शक्नोति करोति। द्वेषिणः अर्थात शत्रुजनान हितान मित्राणि करोति। सत्कर्म द्वारा शत्रु अपि मित्रं भवति। परोक्षम अतीन्द्रियम यद विषयम अस्ति, यह विषयः अतीन्द्रियो यह विषयः अस्ति, तम प्रत्यक्षम दृष्टि गोचरम कुरुते करोति तत्क्षणात्। साक्षात् हलाहलम, हालाहलम भयंकरम विषम, हालाहल नामधेयम विषम, अमृतम सुधाम पीयूषम व कुरुते करोति। हे साधु, हे सज्जन, वांछितम इप्सितम अभीष्टम फलम मनोरथम परिणामम भोक्तुम प्राप्तुम लब्धुम ताम पूर्ववर्णिताम पूर्वगुणशीलाम भगवतीम ऐश्वर्यादि षड्गुणोपेताम भगशालिनीम सत्क्रियाम शोभन कर्म उत्तम कर्म आराधय सेवस्व। जीवने सर्वदा सत्क्रियां कुरु। व्यसनैः दुर्व्यसनैः विपत्तिभिः विपुलेषु अत्यधिकेषु गुणेषु अविद्वत्तादिषु आस्थाम आसक्तिम वृथा व्यर्थम मा कृथा मा कुरु। भावार्थ अस्ति यस्य हे सत्पुरुष, सत्कर्मणे महत्वम अत्यधिकम विद्यते। इदम सत्कर्म दुर्जनान सज्जनान करोति, अज्ञान पंडितान करोति, शत्रून् मित्राणि करोति, परोक्षम जनम समक्षम करोति, विषम अमृतम विदधाति करोति, अतः अभिष्टम फलम लब्धुम ताम ऐश्वर्यशालिनीं सत्क्रियां सेवस्व। एतद् वाक्यं प्रायशः ग्रामीण क्षेत्रेषु अपि ये निरक्षराः जनाः सन्ति तेपि वदन्ति सत्कर्म कुरु सत्कर्म कुरु।
वस्तुतः साक्षराः एव न सन्ति किन्तु विद्वांसः सन्ति ते। उत्तमानि कर्माणि कुरु, उत्तमानि कर्माणि कुरु, उत्तम कर्मणां फलमेव उत्तमं भवति। दुःख भूयिष्ठेषु अन्येषु गुणेषु आसक्ति नैव करणीया। अतः सर्वदा सत्क्रियायाः एव आश्रयः प्राप्तव्यः। व्याकरणं विदुष इत्यत्र विद्वान् विद्वांसो विद्वांसः विद्वांसं विद्वांसो विदुषः द्वितीयाः बहुवचने अस्ति रूपं। विद् धातु शत्री विदे शत्रु वसु कर्णेन वस्वन्त शब्दः अस्ति विद्वस्, द्वितीया बहुवचने रूपम् अस्ति विदुषः। द्वेषी द्वेषिणौ द्वेषिणः णिनि प्रत्यान्तः द्वितीय बहुवचनान्तं पदम्। प्रत्यक्षम् अक्षणोः प्रति अविभावः अस्ति प्रत्यक्षं। परोक्षम् अक्षणः परः। वाञ्छ तयकरणेन वाञ्छितं भुज धातुः तुमुन् प्रत्ययेन भोक्तुं भगवती मतुः करणेन भग शब्दात् मतुः करणेन स्थित विवक्षायाम् उगितस्य द्वारा ङीप् करणेन द्वितीयाय एकवचने भगवती इति पदं भवति। व्यसनं विपदि भ्रंशे दोषे पर्यायः। पीयूषम् अमृतं सुधा, सुधा अमीय पीयूषम् अमीयम् अमीय अपि अस्ति। शार्दूल विक्रीडितम् अत्र छन्दः। अत्रापि हेतु सत्क्रिया नामक हेतु अस्ति। सा तद हेतु वाक्यार्थ रूपेण वर्णितम् अस्ति, अतः काव्यलिंगम अलंकारः अत्रापि अस्ति। अग्रिमं श्लोकं पठामः। गुणवद गुणवद वा कुर्वता कार्यजातं परिणतिरवधार्या यत्नतः पंडितेन। अतिरभसकृतानां कर्मणामाविपत्ते भवति हृदयदाहि शल्यतुल्यो विपाकः। गुणवद गुणवद्वा पूर्वता कार्यजातं परिणतिरवधार्या यत्नतः पंडितेन। अतिरभसकृतानां कर्मणामाविपत्ते भवति हृदयदाहि शल्यतुल्यो विपाकः। गुणवद गुणवद्वा कुर्वता कार्यजातं परिणतिरवधार्या यत्नतः पंडितेन। अतिरभसकृतानां कर्मणामाविपत्ते भवति हृदयदाहि शल्यतुल्यो विपाकः। गुणवत् गुणवत् वा जस्तो संधि अस्ति। गुणवत् वा जस्तो संधि अत्रापि। पूर्वता कार्यजातं, जातं नाम समूह, कार्याणां जातं कार्यजातं। परिणतिः अवधार्या ऋतु संधि यत्नतः पंडितेन। अतिरभस कृतानां, अतिरभस कृतानां, अतिरभस कृतानां कर्मणाम्। अतिरभसेन कृतानाम् अतिरभसकृतानां तृतीय स्यादत्। कर्मणाम् आविपत्तेः भवति हृदय ऋतु संधि अस्ति। विपत्तिः आविपत्ति आविपत्तेः हृदयदाहि हृदयं दहति तच्छीलः हृदयदाहि उपसमासः अस्ति। शल्येन तुल्यः शल्यतुल्यः विपाकः विपच्खञ् विपाकः। अस्य प्रसंगे अस्ति तत्र कवि उपदेशं ददाति। उपदिशति यत् प्रत्येकं कार्यस्य परिणामं सुविचार्य एव कार्यजातं कार्यसमूहं कार्यं करणीयम्। अर्थात सम्यक प्रकारेण विचार्य एव सहसा विदधीत न क्रिया। अर्थात किमपि कार्यं न कुर्यात् सहसा अकस्मात् सुविचार्य एव कार्याणि कर्तव्यानि इति अत्र वर्णितमस्ति।
कर्माणि तु कर्तव्यानि किन्तु विचार्य कर्तव्यानि। पदच्छेदः कृतः एव। अन्वय अस्ति गुणवत् गुणवत्वा कार्यजातं कुर्वता कुर्वता पंडितेन परिणतिः यत्नते अवधार्य। कुर्वता पंडितेन परिणति यत्नते अवधार्य। किमर्थम्? अतिरभसकृतानां कर्मणां शल्यतुल्यः विपाकः आविपत्तेः हृदयदाही भवति। अतः व्याख्यानं कुर्मः। गुणवत् गुणाः सन्ति अस्मिन् गुणयुक्तम् अगुणवत् वा गुणरहितं वा कार्यजातं कार्यसमूहं कुर्वता सम्पादयता पंडितेन विदुषा बुद्धिमता जनेन परिणति परिणामः यत्नतः सावधानी पूर्वकं यत्नपूर्वकं अवधार्य अनुचिन्तनीय चिन्तनीय विचारणीय कि एतस्य परिणामः कः भविष्यति। गुणवत् कार्यं भवेत् अथवा अगुणवत् कार्यं भवेत्, कीदृशमपि कार्यं भवेत्, तत्कार्य कुर्वता पंडितेन तस्य परिणामः अवश्यमेव चिन्तनीय। अतिरभसकृतानां रभस नाम वेगः त्वरया अतिरभसकृतानां अत्यंत शीघ्रतया कृतानां विहितानां कर्मणां कार्याणां शल्यतुल्यः शल्य समानः बाणस्य अग्रभागे उच्यते शल्य कंटक समानः विपाकः परिणामः आविपत्तेः विपत्तिपर्यन्तं मरणं यावत् हृदयदाही भवति। हृदयं दग्धुं शीलमस्य उपसमासः अस्ति अत्र, अर्थात हृदयं दहति मनः संतापयति मनः संतापकारी भवति जायते। अतः विचार्य करणीयं यदि बहुशीघ्रतायां कर्माणि आचरितानि तर्हि तस्य विपाकः तस्य फलं शल्यतुल्यः मरणं यावत् आमरणम् आविपत्तेः विपत्तिपर्यन्तं यावत् विपत्ति जीवने नागच्छति तावत् पर्यन्तम् अन्तिम विपत्ति मरणमेव अस्ति। तो मृत्युं यावत् आमृत्यु हृदयदाही भवति मनः संतापकारी जायते। कविः उपदिशति यत् मतिमान् नरः गुणयुक्तं गुणरहितं वा कार्यसमूहं सम्पादयन् पूर्वमेव सम्यक् विचार्य कार्यं कुर्यात् तस्य कर्मणः परिणामः अपि सुविचारणीयः। यतस्तु परिणाम विवेचनं विनैव अतित्वरया कार्यं सम्पादयेत् चेत् सम्पादितानां कार्याणां फलं मृत्युपर्यन्तं बाणाग्र सदृशं पीडादायकं मनः संतापकारी भवति। व्याकरणं गुणवत् गुणशब्दात् तद्धितः मतु प्रत्ययः अगुणवत् न गुणवत् अत्रापि मतु कर्मजातं कर्मणा जातं कर्मजातं षष्ठी नास्ति। परिणति परिणमवर्तिन प्रत्यय परिणति ही यत्न तसिल प्रत्यय यत्नतः अवधार्य अवध्रीणत अवधार्य स्त्रीक्षयम् अवधार्य विपाक विपच घय विपत्ते विपद तीन और पंचमी मध्ये भवति विपत्ते। रभसो वेग हर्षय वेगः रभसः हर्ष ये पर्यायाः सन्ति। मालिनी अत्र छन्दः गुणवत् अगुणवत् अत्र उपमा अस्ति एव उपमालंकारः पुनः अर्थान्तन्यासालंकारः अपि भवति। सूक्ति अस्ति अत्र अर्थान्तन्यासालंकारः अपि अस्ति। अस्तु भवद्भ्यः सर्वेभ्यः नमो नमः। वयं पुनः अग्रिम कालांशे मिलामः।